नमस्कार, आप सभी का स्वागत है किस्से और कहानियों में टेल्स फ्रॉम the heart. आज हम श्री राम रक्षा स्तोत्र का पाठ करेंगे। आज रामनवमी है और आप सभी को रामनवमी की हार्दिक शुभकामनाएं और भगवान श्री राम का आशीर्वाद आप सब पर बना रहे, ऐसी मेरी शुभकामना है। और जो आपको ये राम रक्षा स्तोत्र पसंद आता है तो please like, share and subscribe करें और कमेंट बॉक्स में जय श्री राम जरूर लिखिए, जो लिखना आप भूल जाते हैं। तो चलिए शुरू करते हैं श्री राम रक्षा स्तोत्रम। श्री राम रक्षा स्तोत्रम श्री गणेशाय नमः। अस्य श्री राम रक्षा स्तोत्र मंत्रस्य बुद्ध कौशिक ऋषि श्री सीता रामचंद्र देवता अनुष्टुप छंदः सीता शक्ति श्रीमद् हनुमान किलकम श्री सीता रामचंद्र प्रीत्यर्थे जपे विनियोगः। अथ ध्यानम। ध्यायेदाजानुबाहुं द्रक्षर्धनुशनं बद्धपद्मस्थानं पीतं वस्नां नवकमलदलस्पर्धि नेत्रं प्रसन्नं वामाकरूढ सीता मुक्कमलमिलोचनं निर्दाभं नानालङ्कारदीप्तं दधत्मुरुजटामण्डनं रामचन्द्रम् इति ध्यानम्। चरितं रघुनाथस्य सत्कोटिप्रविस्तरम् एकेकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं शासितुं धनुर्पाणिं नक्तचरान्तकं स्वलीलया जगत्रातुं मा विपूर्तमञ्जं विभुं राम रक्षां पठेत् प्राज्ञः पापगणिं सर्वकामदां शिरो मे राघव पातु भालं दशरथात्मज कौशले दशो पातु विश्वामित्रप्रियः श्रुति घ्राणं पातु मक्त्राता मुखं सौमित्री वत्सलः जिह्वा विद्यनिधि पातु कण्ठं भरतवन्दितः स्कन्दो दिव्यायुत् पातु भुजो भग्नेशकार्मुकः करो सीतापति पातु हृदयं जामदग्न्यजित् मध्यं पातु खर्ध्वंशी नाभिं जाम्बवदाश्रय सुग्रीवेशकटी पातु शक्तिं हनुमत्प्रभु उरुरघुत्तमः पातु रक्षः कुलविनाशकृत् जानुनि सेतुकृत् पातु जङ्घे दुष्मुखान्तक पादौ श्री विभीषणश्रीधः पातु रामोऽखिलं वपु एतां रामबलोपेतां रक्षां यः सुकृति पठेत् स चिरायु सुखी पुत्री विजय विनयी भवेत्। पाताल भूतल व्योम चारिणश्छन्दं चारिणः न द्रष्टुमपि शक्तास्ते रक्षितं राम नामभि रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापे भुक्तिं मुक्तिं च विन्दति। जगज्जैत्रैकमन्त्रेण राम नाम्नाभिरक्षितं यः कण्ठे धारेतस्य करस्ताः सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः रामः कल्पवृक्षाणां विरामः सकलापदाम् अभिराम स्त्रीलोकानां रामः श्रीमानसन प्रभु तरुणो रूपसम्पन्नो सुकुमारो महाबलो पुण्ड्रीक विशालाक्षो चैर्कृष्णाजिनाम्बरो फलमूलशीनो दान्तो तापसो ब्रह्मचारिणो पुत्रो दशरथस्येतो भ्रातरो रामलक्ष्मणो शरणयो सर्वसत्त्वानां श्रेष्ठो सर्वधनुष्मतां रक्षः कुलनिहन्तारो त्रायतां नो रघुत्तम आतशज्धनुषा विशुस्पर्शा वक्षया शुग्निशङ्गशङ्गिनो रक्षणाय मम राम लक्ष्मणा वग्रत पथि सदैव गच्छताम्। सनद्य कौची खड्गी चा बाणधारो। युवा गच्छन् मनोरथश्चक्राम्। रामः पातु स लक्ष्मणः। रामो दशरथे सुरो लक्ष्मणो चरो बली काकुतस्थपुरुषपूर्ण कौशल्यै रघुत्तमः। वेदान्त वैद्यौ यज्ञेश पुराण पुरुषोत्तमः जानकी वल्लभः श्रीमान् प्रमे पराक्रमः। इत्येतानि जपत् नित्यं मद्भक्त श्रद्धान्वन्ति अश्वमेधायुत पुण्यं सम्प्राप्नोति न संशयः। रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामाभिर्दिव्यन्ते संसारिणो नरः। रामं लक्ष्मणं पूर्वजं रघुवरं सीतापति सुन्दरं काकुतस्थं करुणावर्णं गुणनिधिं विप्रप्रियधार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तिमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। रामाय रामभद्राय रामचंद्राय वेत्से रघुनाथाय नाथाय सीताय पत्ये नमः। श्री राम राम रघुनंदन राम राम श्री राम राम भरताग्रज राम राम श्री राम राम रणकर्कश राम राम श्री राम राम शरणं भव राम राम। श्री रामचंद्र चरणो मनसा स्मरामि श्री रामचंद्र चरणो वत्सा गृह्णामि श्री रामचंद्र चरणो शेषा नमामि श्री रामचंद्र चरणो शरणं प्रपद्ये। माता रामो मात्पिता रामचंद्रः स्वामी रामो मत्सखा रामचंद्रः सर्वस्व मे रामचंद्रो दयालो नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे च तु जाना जनकात्मजा पुरतो मारुति तस्य तं वन्दे रघुनंदनं लोकाभिरामं रणरंधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तरं श्रीरामचंद्रं शरणं प्रपद्ये। मनोजं मारुततुल्यवेगं जितेन्द्रं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कुजितं राम रामेति मधुरं मधुराक्षरम् आर्योहं कविता शाखं वन्दे वाल्मीकि कोकिलम्। आपदां प्रहार्तारां दातारां सर्वसंपदां लोकाभिरामं श्रीरामं भूयो नमाम्यहम्। भर्जनं भवबीजानामर्जनं सुखसंपदां तर्जनं यं दूतानां राम रामेति गर्जनं रामो राजमणि सदा विजयते। रामं रमेशं भजे रामेणाभिहतानि शाचर्चं रामाय तस्मै नमः। रामात्रास्ति परायणं परतरं रामस्य दासोऽम्यहं। रामे चित्लय सदा भवतु मे भो राम मामुद्धर। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम ततुल्यं राम नाम वरानने। इति श्री बुद्ध कौशिक विरचितं श्री राम रक्षा स्तोत्रं संपूर्णं। श्री सीता रामचंद्रार्पणमस्तु। जो आपको यह श्री राम रक्षा स्तोत्र पसंद आया हो तो please like share and subscribe करें। कमेंट बॉक्स में जय श्री राम लिखें और देखने के लिए धन्यवाद। जय हिंद, जय भारत।